श्री साइनादमहिमान्वितस्तोत्रं सदा सस्वरूपं चिदानन्दकन्दं जगत्सम्भवस्थानसंहारहेतुं स्वभक्ते च या मानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं सायि नादं भवद्वान्तविद्वंसमाताण्डमीजं मनोवागतीतं मुनिर्ज्ञानगम्यं जगद्व्यापकं निर्मलं निर्गुण त्वां नमामीश्वरं सद्गुरुं सायि नादं भवं जनानाम् स्वपादाश्रितानां स्वभक्तिप्रियानां समुद्धारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं सायिनादं सदा निम्बवृक्षस्य मूलादिवासात् सुदश्राविणं तिक्तमप्यप्रियन्तं तरुङ्कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं सायि नादं सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या सपर्यादिसेवां नृणां कुर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं सायि अनेका श्रुता तज्जलीलाविलासै समाविष्कृते शानभास्वत्प्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं सायिनादं सतां विश्रमा राममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नमद्भे जनामोदं भक्तभद्रप्रदन्तं नमामीश्वरं सद्गुरुं सायिनादम् अजन्माज्यमेकं परं ब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवद्दर्शनास्सं पुनीतः प्रबोहम् नमामीश्वरं सद्गुरुं सायिनादं श्री साई स कृपानिदे युष्मत्पादरज प्रभावमतुलं दातापि भक्ता क्षमा सद्भक्ता शरणं सम्प्राप्तितोऽस्मि प्रभो साई परे नान्यच्चरण्यं मम साईरूपधर राघवोत्तमं भक्तकामविबुदद्रुमं प्रभुं माययोपहतचित्तशुद्धये चिन्तयाम्यहमहर्निशं मुदा शरःसुधांसुप्रतिमप्रकाशं कृपातपत्रं तव सायि नादा त्वदीयपादाब्जसमाश्रितानां स्वच्छायया तापमपकरोतु उपासनादैवतसायि नादा तवैर्मयोपासनास्तु तस्त्वं रमेन्मनो मे तव पादयुग्मे भृङ्गो यदाब्जे मकरन्दलुब्धौ अनेकजन्मर्जितपापसंक्षयो भवेद्भवत्पादसरोज दर्शनात् क्षमस्व सर्वानपराधपुञ्जकान् प्रसीद साई सद्गुरो सद्गुरोदयानिधे श्री त्वत्पादसेव नरता सततं च भक्त्या संसारजन्यधुरितौ गविनिर्गतास्ते परमं समवाप्नुवन्ति स्तोत्रमेत्तत्पठेद्भक्त्या यो नरस्तन्मना सदा सद्गुरो सायिनादस्य कृपापात्रं भवि कृपापात्रं कृपात्रं कृपापात्रं ध्रुवं